नमस्ते, मम नाम निश्चलः। अहं पञ्चम्यां कक्षायां पठामि। इदानीम् अहं काणिपाकं वरसिद्धिविनायकस्य कथां वदामि। काणिपाकं विनायकमन्दिरं, काणिपाकं आन्ध्रप्रदेशं, चित्तूरुनगरतः 12,000 मानाः। स्थापितुं 1,000 वर्षस्य पूर्वं देवः ओम श्री काणिपाकं वरसिद्धिविनायकः। कथां। एकदा त्रयः भ्रातरः बहुधा नदी समीपं जीवनं कुर्वन्ति स्म। एकः भ्राता मूकः, एकः भ्राता विकर्णः, एकः अन्धः च। ते भूमिम् उपपायनं कर्तुम् इच्छन्ति। यदा नदी शुष्यति अभवत् तदा ते कूपं कायन्ति। तस्याः कणित्रम् एकं शिलाखण्डं प्रहरति। रक्तं झटिपि शिलाखण्डतः प्रसरति। रक्तं कुतः आगच्छति इति कुतूहलेन भ्रातरः गभीरं मुद्दन्ति। ते दृष्टवन्तः तत् शिलाखण्डं भगवतः विनायकस्य मूर्ति आसीत्। ते भ्रातरः तस्य ग्रामस्य जनैः सह भगवन्तं विनायकं प्रार्थितवन्तः। प्रार्थनानन्तरं भगवान् तेषां भ्रातॄणाम् अङ्गवैकल्यता निवृत्तवान्। तत्कारणात् देवस्य नाम अपि वरसिद्धिविनायकम् इति प्रचलति। रक्तेन जलेन च एकाकाणि इत्युक्ते 57,600 square feet भूमिं शुद्धा अभवत्। अतः परं तत् क्षेत्रं स्थानीयभाषायां काणिपारकम् इति प्रचलति। कालानन्तरं तत् नगरं काणिपाकम् इति विकृत। ते भ्रातरः भूमिं चिपिटीकृताः प्रति भगवतः विनायकस्य देवालयः निर्मिताः। अतः परं सा मूर्ति वर्धमाना अस्ति। तत्कारणात् देवस्य कवचस्य परिवर्तनम् आवश्यकम् आसीत्। तानि सर्वाणि पुरातनकवचानि सन्दर्शनार्थं देवालये सन्ति। प्रतिदिनम् अभिषेकार्थं तस्य कूपस्य जलस्य विनियोगः भवति। इति वरसिद्धिक्षेत्रस्य वृत्तान्तम्। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा, निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। एकदन्तं शूर्पकर्णं गजवक्रं चतुर्भुजं, पाशाङ्कुशधरं ध्यायेत् श्री काणिपाकवरसिद्धिविनायकम्। धन्यवादः।